मुनित्रयम् अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि आ इ उनर लुक ए ओं ऐ औ छयवरट लण यमगणनम् जभै घडदश जवगडदश खप चटत चटत कपै शससर इति माहेश्वराणि सूत्राणि सूत्रपाठः सप्तमोऽध्यायः चतुर्थः पादः वरुण आदित्य नंदूरी अस्ति वा भवान् वरुण आदित्य नंदूरी नास्ति पृथ्वी अभूत् वैष्णवी अभूत् कल्याणी वैष्णवी आम महोदय वैष्णवी आम महोदय श्रूयते वा somehow I'm not hearing your this one and just see if my problem is there okay वैष्णवी वदतु अस्ति वा भवति आम महोदय नौचङ्युपधाया ह्रस्वः नौचङ्युपधाया ह्रस्वः नौचङ्युपधाया ह्रस्वः नाग्लोपि शास्वृदिताम् नाग्लोपि शास्वृदिताम् नाग्लोपि शास्वृदिताम् भ्राज भास भाष दीप जीव मील पीडामन्यतरस्याम् भ्राज भास भाष दीप जीव मील पीडामन्यतरस्याम् भ्राज भास भाष दीप जीव मील पीडामन्यतरस्याम् लोपः पिबते रीच्चाभ्यासस्य लोपः पिबते रीच्चाभ्यासस्य लोपः पिबते रीच्चाभ्यासस्य तिष्ठतेरित् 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 जिघ्रतेर्वा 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 उर्रुत् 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 नित्यं छन्दसि नित्यं छन्दसि नित्यं छन्दसि दयतेर्दिगिलिटि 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 ऋतश्च संयोगादेर्गुणः ऋतश्च संयोगादेर्गुणः ऋतश्च संयोगादेर्गुणः ऋच्छत्रुताम् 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 दृ दृ प्राम ह्रस्वो वा श्रीदृ प्राम ह्रस्वो वा श्रीदृ प्राम ह्रस्वो वा केणः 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 न कपि न कपि न कपि आपोन्यतरस्याम् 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 रुद्रशोङि गुणः रुद्रशोङि गुणः रुद्रशोङि गुणः अस्यते स्थुक् अस्यते स्थुक् अस्यते स्थुक् श्वयतेरः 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 पतःपुं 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 वचउं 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 शीं सार्वधातुके गुणः शीङ्गस्सार्वधातुके गुणः शीङ्गस्सार्वधातुके गुणः अयङ्ङिति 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 उपसर्गाध्रस्व ऊहतेः उपसर्गाध्रस्व ऊहतेः उपसर्गाध्रस्व ऊहतेः एतेर्लिङि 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 अकृत्सार्वधातुकयोर्दीर्घः अकृत्सार्वधातुकयोर्दीर्घः
अकृत सार्वधातुकयोर्दीर्घः च च्वौच च्वौच रीङ्घृतः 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 रिंशयग्लिङ्षु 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 गुणोर्तिसंयोगाद्योः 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 यङि च यङि च यङि च ईघ्राद्मोः ईघ्राध्मोः ईघ्राध्मोः अस्य च्वौ अस्यच्वौ अस्यच्वौ क्यचि च क्यचि च क्यचि च अशनायोदन्यधनया बुभुक्षा पिपासा गर्थेषु अशनायोदन्यधनाया बुभुक्षाक्तिपासागर्धेषु अशनायोदन्यधनाया बुभुक्षाक्तिपासागर्धेषु न छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य दुरस्युर्द्रविणस्युर्वृषण्यतिरिषण्यति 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 अश्वाघस्यात् अश्वाघस्यात् देवसुम्नयोर्यजुषि काठके देवसुम्नयोर्यजुषि काठके देवसुम्नयोर्यजुषि काठके कव्यध्वरपृथनस्यर्चिलोपः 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 द्यतिष्यति मास्थामित्तिकिति द्यतिष्यति मास्थामित्तिकिति यतिष्यति मास्थामित्तिकिति शाच्छोरन्यतरस्याम् शाच्छोरन्यतरस्यां शाच्छोरन्यतरस्यां दधातेर्हिः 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 महोदय जहा 41 और अस्तु धन्यवादः धन्यवादाः महोदय स्मॉल डाउट सूत्र 32 सूत्र 32 अटेंड यस सर 32 नक्षंदसी विच वन सर 32 नक्षंदसी नक्षंदसी देयर इज अ तका राइट हियर 35 रादर नक्षंदसी अपुत्रस्य So this chapter is here, Nachandasya Patrasya, right? That's how it should be said. Because there is a Tugagama. After the Tugagama, you get Chutva Sandhi and Cha comes. Nachandasya Patrasya. Che Cha is the Sutra. Che Che, yes, yes. As per Sutra Che Cha, You get Tugagama here. Tugagama will become cha because of Shutva, Stoschunaschu. Right. Okay. So it should be said Nachandasya Putrasya, right? Yes, yes. It has to be said. When splitting, it will be Nachandasi Aputrasya. Correct. Very good, sir.